सर्वेभ्यः लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। लघुसिद्धान्तकौमुद्याः हल्सन्धिप्रकरणम् अद्य वयम् आरभामहे। अस्माकं प्रक्रमे अयं षष्ठः अध्यायः। तत्र गतेषु पञ्चसु अध्यायेषु आदौ अस्माभिः संज्ञाप्रकरणं दृष्टं, यत्र माहेश्वरसूत्राणि, प्रत्याहारनिर्माणं, वर्णानां ज्ञानं, वर्णप्रभेदाः कथं भवन्ति, तेषां स्थानं प्रयत्नः कीदृशः, तदाधारेण सवर्णसंज्ञा, सवर्णग्रहणं, संहिता, संयोगः, पदम् इत्येताः संज्ञाश्च अस्माभिः संज्ञाप्रकरणे दृष्टाः। ततः अच्सन्धिप्रकरणे अच्सन्धयः, यण्सन्धिः, अयादिसन्धिः, ततः एकादेशाधिकारः, एकः पूर्वपरयोः इत्यधिकारे गुणवृद्धिपररूपसवर्णदीर्घ पूर्वरूपसन्धयः ज्ञाताः। गोशब्दस्य विशिष्टानि सूत्राणि ज्ञातानि। प्रकृतिभावः, तत्र निमित्तद्वयं, प्लुतः प्रगृह्यः इति, अतः प्लुतविधायकं सूत्रं, प्रगृह्यसंज्ञाविधायकानि सूत्राणि च अस्माभिः दृष्टानि। इदानीम् अस्मिन् अध्याये हल्सन्धिप्रकरणं, तत्र अस्माकं प्रक्रमे आहत्य लघुसिद्धान्तकौमुद्याः चत्वारि प्रकरणानि अधीयन्ते, संज्ञा, अच्सन्धि, हल्सन्धि, विसर्गसन्धि इति। एतावता संज्ञाप्रकरणम्, अच्सन्धिप्रकरणं दृष्टं, हल्सन्धिप्रकरणं, विसर्गसन्धिप्रकरणम् इति प्रकरणद्वयम् अवशिष्टमस्ति। तत्र हल्सन्धिप्रकरणं भागद्वये अथवा अध्यायद्वये पश्यामः, विसर्गसन्धेः एकः अध्यायः, एवञ्च इतोपि त्रयः अध्यायाः अवशिष्टाः सन्ति। शक्यते चेत् मासत्रये समापयितुम् इच्छा अस्ति, अथवा मासचतुष्टयं प्रायः भवेत्। सो पूर्वं यच्चिन्तितं तदपेक्षया बहु अधिकमेव, किन्तु तत्र अध्येतॄणां संख्या अपि अधिका। प्रारम्भिकः भागः, यत्र कुत्रापि शास्त्रे प्रवेशः मन्दमेव, शनैः एव कर्तुं शक्यते इत्यतः चिन्ता नास्ति, किन्तु टु प्लान् युवर् अदर् एक्टिविटीस् प्रायः मासत्रयम् अथवा परीक्षा इत्यादि सर्वम् आहत्य मासचतुष्टयं यावत् इदं गच्छेत् इत्यस्ति। अस्मिन् अध्याये हल्सन्धिप्रकरणस्य प्रथमः भागः अधीयते। तत्र सन्धयः एव, यथा पूर्वं जष्ट्वसन्धिः, चर्त्वसन्धिः, श्चुत्वं, ष्टुत्वम्, अनुनासिकसन्धिः, परसवर्णसन्धिः, पूर्वसवर्णसन्धिः, छत्वसन्धिः, अनुस्वारः, परसवर्णः, ततश्च मकारस्य केचन आदेशाः दीयन्ते। एतत् सर्वमपि अस्मिन् अध्याये वयं पश्यामः। अस्य अध्यायस्य मौखिकाभ्यासः भवति अष्टमाध्याये चतुर्थपादे अन्तिमः भागः, वस्तुतः अष्टाध्याय्याः अन्तिमः भागः अयम्। अत्रैव प्रायः एते सर्वे हल्सन्धयः सन्ति, केचन कानिचन सूत्राणि पूर्वमपि सन्ति अष्टमाध्यायस्य द्वितीयपादे, तृतीयपादे, किन्तु अस्माभिः इदानीं यः सन्धिः अधीयते तानि सूत्राणि प्रायः अत्र सन्ति। अपि च एतेषां मौखिकाभ्यासः अत्यन्तं मुख्यः, पूर्वतन अध्यायेषु अपि अस्माभिः कृतः, किन्तु तदपेक्षया अत्र सूत्रक्रमस्य ज्ञाने प्रयोजनं महद् भवति, यतोहि इदं त्रिपादी, त्रिपाद्याः अन्तिमः भागः,
त्रिपादीं वयं जानीमः, त्रिपाद्यां पूर्वं प्रति परं शास्त्रम् असिद्धं भवति। अतः यदा वयं क्रमशः सन्धीन् कुर्मः तत्र पूर्वतनसन्धिः एव आदौ करणीयः, तदनन्तरमेव अग्रिमः सन्धिः करणीयः। अतः सूत्रक्रमस्य ज्ञानम् अत्यन्तम् अपेक्षितं भवति। सो ईवन् दोस् हू हव् नाट् मेड् एन् अटेम्प्ट् टु एक्चुअलि मेमोरैज़् द अर्लियर् once, I would very strongly recommend you to memorize this section. It is not much. Chatvarimsham sutramasti stoshchunashchuhu iti ahatya ashtashashtihi sutrani santi, 40 to 68. So it is like not even 30 sutras. It's a small section, but it's very, very important and very useful if you know these in order. अद्य अहं पाठयामि तत्र रमा भगिनी अनुवदति वा स्तोः श्चुनाश्चुः स्तोः श्चुनाश्चुः स्तोः श्चुनाश्चुः ष्टुनाष्टुः श्चुनाष्टुः श्चुनाश्चुः न पदान्ताट्टोरनाम् न पदान्ताट्टोरनाम् न पदान्ताट्टोरनाम् तोः षि तोः षि तोः षि शात् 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 यरोऽनुनासिके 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 अनुनासिको वा अनुनासिको वा अनुनासिको वा अचोरहाभ्यां द्वे अचोरहाभ्यां द्वे अचोरहाभ्यां द्वे अनचि च अनचि च अनचि च नादिन्याक्रोशे पुत्रस्य नादिन्याक्रोशे पुत्रस्य नादिन्याक्रोशे पुत्रस्य शरोचि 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 त्रिप्रभृतिषु शाकटायनस्य त्रिप्रभृतिषु शाकटायनस्य त्रिप्रभृतिषु शाकटायनस्य सर्वत्र शाकल्यस्य सर्वत्र शाकल्यस्य सर्वत्र शाकल्यस्य दीर्घादाचार्याणां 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 छलाञ्जश्चषि झलाञ्जश्चषि झलाञ्जश्चषि अभ्यासे चर्च अभ्यासे चर्च अभ्यासे चर्च खरि च खरि च खरि च वावसाने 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 अणोप्रगृह्यस्यानुनासिकः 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 अनुस्वारस्य ययि परसवर्णः अनुस्वारस्य यै परसवर्णः अनुस्वारस्य यै परसवर्णः वापदान्तस्य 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 तोर्लि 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 उदस्थास्तम्भोः पूर्वस्य उदस्थास्तम्भोः पूर्वस्य उदस्थास्तम्भोः पूर्वस्य झयोहोऽन्यतरस्याम् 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 षष्ठोटि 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 हलोयमान्यमिलोपः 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 झरोझरि सवर्णे झरोझरि सवर्णे झरोझरि सवर्णे
उदात्तादनुदात्तस्य स्वरितः उदात्तादनुदात्तस्य स्वरितः उदात्तादनुदात्तस्य स्वरितः नोदात्तस्वरितोदयम् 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 अगार्ग्यकाश्यपगालवानाम् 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 अ अ अ अ अ अ धन्यवादाः अद्य अस्य अध्यायस्य प्रथमः खण्डः अद्य पीठिकारूपेण कांश्चन अंशान् पश्यामः ततश्च जष्ट्वसन्धिविधायकं सूत्रं पश्यामः हल् सन्धिः तत्र पूर्वमेव दृष्टं सन्धिः नाम व्यत्ययः वर्णव्यत्ययः सन्धिः इत्युच्यते तर्हि हल् वर्णस्य व्यत्ययः हल् सन्धिः इति सामान्यतः वक्तुं शक्यते तत्र हल् सन्धिः द्विविधः इति वक्तुं शक्यते सामान्यतः यथा सन्धिः एवम् एव अत्रापि तत्र आदेशः आगमः इति एतद्वयमपि अत्र विशिष्य हल् सन्धिप्रकरणे प्रथमभागे आदेशाः अधीयन्ते ततः आगमाः अधीयन्ते इति क्रमः अतः अस्मिन् अध्याये वयं के के आदेशाः सन्ति तान् पश्यामः अग्रिमे अध्याये आगमान् पश्यामः अत्रैव वस्तुतः पश्यन्ति चेत् लोपः इत्यपि अस्ति तत्र सूत्रद्वयमेव अस्ति हलोयमां यमिलोपः झरोझरि सवर्णे इति सूत्रद्वयं लोपं विदधाति तत्रापि एकमेव सूत्रम् अत्र अस्ति अतः पृथक् न निर्दिश्यते कृपया सः प्रश्नः मास्तु किमर्थं लोपः आदेशे अस्ति इति लोपः अपि आदेशः इत्येव स्वीक्रियते इति एकः अंशः वेरि टेक्निकलि लोप इस् लैक् जीरो आदेश ओके सो शास्त्रदृष्ट्या तु लोपस्यापि आदेशत्वम् अस्ति अपि च तत्र विशिष्य बहु किमपि नास्ति एकमेव सूत्रमस्ति अतः अत्रैव तदपि अन्तर्भाव्य भागद्वयं कृतमस्ति आदेशाः आगमाः इति प्रायः अत्र यानि नामानि सन्ति तानि ज्ञातानि एव सामान्यतः सन्धिः जष्ट्वसन्धिः चत्वसन्धिः इत्यादि ज्ञायते आगमेषु तु गमुडागमसन्धिं विधाय विहाय अन्येषां ज्ञानं प्रायः न स्यात् तदपि पश्यामः कुत्र कुत्र भवति इति इदानीम् एते आदेशसन्धयः तत्र दशसन्धयः सन्ति मकारस्य आदेशाः इति विशिष्य कानिचन सूत्राणि सन्ति सामान्य व्याकरण अध्ययनकाले प्रायः एतेषाम् अपेक्षा न भवति विरलानि उदाहरणानि अन्ये सन्धयः तु अत्यन्तं प्रसिद्धानि एव सन्ति तत्र वस्तुतः सन्धीनाम् अध्ययनात् पूर्वं केचन बहु मुख्याः अंशाः अस्माभिः ज्ञातव्याः सन्ति विशिष्य वयं यदा पाणिनीयसूत्रं विना व्याकरणस्य अध्ययनं कुर्मः यथा मया उक्तम् एते सर्वेपि सन्धयः ज्ञाताः एव भवेयुः इत्येव अपेक्षा यतोहि सामान्य किं व्याकरण अध्ययनस्तरे एव सर्वेषां हल् सन्धीनाम् इदानीं सर्वासु परीक्षासु संस्कृतभारत्यां शिक्षास्तरे एव हल् सन्धीनाम् अध्ययनम् अस्ति अन्याः अपि परीक्षाः स्वीक्रियन्ते चेदपि एतेषां सन्धीनां सामान्यं ज्ञानं भवत्येव अतः अस्माकं लक्ष्यं तत् न किन्तु यदा वयं पाणिनीयरीत्या एतान् सन्धीन् पठामः तत्र कश्चित् भेदः भवति क्वैट् एन् अमौण्ट् आफ् वाट् यु काल् अन्लर्निङ्ग् एण्ड् रीलर्निङ्ग् ईस् रिक्वैर्ड् एस्पेशलि इन् हल् सन्धि एण्ड् विसर्गसन्धि अच् सन्धिप्रकरणे
किञ्चित् सरलमेव आसीत्। तत्र सन्धिः इत्युक्ते यण् सन्धिः वृद्धिसन्धिः सर्वं ज्ञायते। तत्र सूत्रं किम् इत्येव ज्ञातं, कानिचन विशिष्टानि सूत्राणि ज्ञातानि, किन्तु तदपेक्षया अपि हल्सन्धौ विसर्गसन्धौ कश्चित् विशेषः अस्ति। यदा वयं पाणिनीयदृष्ट्या सन्धिं कर्तुं प्रयतामहे तत्र कश्चन भेदः अस्ति। तत् किं भवति इति आदौ अहं किञ्चित् वक्तुं प्रयत्नं करोमि, किञ्चित् ज्ञायते। यथा यथा वयं सन्धीन् पश्यामः अन्ते प्रायः इतोपि सम्यक् अस्य अवगमनं स्यात्, तत्तु अहं वदामि। इदं वयं जानीमः, संहिता इति सर्वेषां सन्धीनां प्रीरिक्वेसिट् भवति। सन्धिं कर्तुं संहिता अपेक्ष्यते। तत्र षष्ठाध्याये अपि संहितायाम् इति अधिकारः आसीत्, इदानीम् अष्टमाध्याये अपि संहिताधिकारः अस्ति। अतः संहितायां सत्यां सन्धिः भवति। संहिता क्वचित् नित्या भवति, क्वचित् अनित्या भवति। यथा संहिता एकपदे नित्या, नित्या धातूपसर्गयोः, नित्या समासे, तत्र अस्माकं चाय्स् नास्ति, सन्धिः निश्चयेन करणीयः। किन्तु यदा यत्र संहितायाः विवक्षाधीनत्वं भवति, तत्र संहिताभावे एकं रूपं भवति, संहितायां सत्याम् एकं रूपं भवति, किल? यथा इदानीम् इति एव इत्यस्ति, संहिता नास्ति चेत् इति एव इत्येव वक्तुं शक्यते, संहिता अस्ति चेत् तत्र इको यणचि इत्यनेन यण् सन्धिः इत्येव इति रूपं भवति। प्रायः ज्ञाताः तौ एव सन्धिः, संहितायां तावेव ता एव इति रूपद्वयम्। राम इति इत्यस्ति, तत्र सन्धिः संहिता अस्ति चेत् रामेति इति भवति। मम अपेक्षा, मम अपेक्षा, तत्र एकः तत्रैकः, इदं सर्वं ज्ञायत एव। अत्र विशिष्य किमपि नास्ति। सूत्राणि अपि वयम् इदानीं जानीमः, यण्येचोयवायावः आद्गुणः इत्यादि। अत्र सर्वत्र किमस्ति, संहिताभावे पृथक् पृथक् तिष्ठन्ति पदानि। यदा सन्धिः अस्ति इतः आरभ्य, सो इदमेव स्टार्टिङ्ग् पायिण्ट् इति भवति, इतः आरभ्य अत्र इकारः अस्ति, इकारस्य स्थाने वयं यकारादेशं कुर्मः, तदा इदं रूपं लभ्यते इत्येव। अत्रापि औकारस्य स्थाने तौ एव इत्यस्ति, तत्र औकारस्य स्थाने आवादेशं कुर्मः, ततश्च वकारस्य लोपं कुर्मः। अत्र सर्वत्रापि, सो दिस् फार्म् इस् द स्टार्टिङ्ग् पायिण्ट्, वि स्टार्ट् फ्रम् हियर्, देर् इस् सम् सूत्र विच् गिव् सम् ट्रान्स्फर्मेशन्, देन् वि गेट् द अदर् फार्म्, रैट्? अत्र सन्देहः न स्यात्। विशिष्य इदानीमेव परीक्षा लिखिता इत्यतः इदं तु बहु सरलमस्ति। एवमेव यदा वयं हल्सन्धिं विसर्गसन्धिं वा पश्यामः, तत्रापि रूपद्वयं भवति संहिताभावे संहितायां। यथा रामः अपि इत्यस्ति, रामोऽपि इत्यस्ति, गुरुः एव गुरुरेव, तत् च तच्च, षट् मासाः षण्मासाः, शरत् इन्दुः, पृथक् पृथक् पदम्, अत्र समासः नास्ति। समासः चेत् एवं संहिताभावे इति वक्तुं न शक्यते। शरत् इति पृथक् पदम्, इन्दुः इति पृथक् पदं, शरदिन्दुः। वयं सर्वे अहमपि किं कुर्मः, रामः प्लस् अपि ईक्वल्स् रामोऽपि, तदेव तथैव अस्माभिः सन्धेः अध्ययनं क्रियते, गुरुः प्लस् एव ईक्वल्स् गुरुरेव इति। किन्तु यदा वयं सूत्राणि पश्यामः, रामः प्लस् अपि इति आरम्भः क्रियते चेत् रामोऽपि इति प्राप्तुं नैव शक्यते। There is no sutra which will convert this visarga to give the ukara or whatever we need here. So, Ramaha api iti arabhya, vayam sutram kimapi upayujya, Ramopi iti praptum na shaknumaha. Atra sarvatra api tathaiva.
गुरुः एव इति आरम्भः क्रियते चेत् तत्र केनापि सूत्रेण गुरुरेव इति कर्तुं न शक्नुमः। इदं रूपं शुद्धमेव, रामः अपि इति शुद्धं, रामोऽपि इत्यपि शुद्धं, किन्तु रामः अपि इत्यारभ्य रामोऽपि इति प्राप्तुं न शक्यते। दट् इस् आल् ऐ एम् सेयिङ्ग्। दिस् इस् करेक्ट्। You have two forms, both are correct forms. If there is no samhita, you have Ramaha api. If there is samhita, you get Ramopi. Both are correct. But in the process, like I say, when writing the sandhi for yan, I start with iti api, then I get ityapi. You cannot do here. Tarhi kim bhavati atra eteshu sarveshu iti chet, tatra एवं भवति। संहितायां रूपम् इति एकमस्ति, संहिता अभावे रूपम् इत्यस्ति, उभयोः प्रारम्भरूपम् इति किमपि भवति। पूर्वं किञ्चित् रूपं भवति, ततः संहिता नास्ति चेत् किञ्चित् सूत्रं प्रवर्तते, संहिता अस्ति चेत् अन्यत् सूत्रं प्रवर्तते। सो इट् इस् नाट् directly from here to here, you cannot go. You have to take one step backward in the process and then the process branches out. Purvam anyat kimapi rupam bhavati, tataha samhita nasti chet avasanam ityuchyate. So it means that word is the end, there is no nothing else following. Tada anyat kimapi sutram bhavati, ataha bhinnam rupam bhavati. संहिता अस्ति चेत् अन्यानि सूत्राणि भवन्ति, ततः भिन्नं रूपं भवति इति अयं क्रमः हल्सन्धौ विसर्गसन्धौ भवति। साक्षात् संहिताभावे यद्रूपम् अस्ति तत् स्वीकृत्य वयं परिवर्तनं कर्तुं न शक्नुमः। उदाहरणार्थम् इदानीं यथा उक्तं रामोऽपि इत्यस्ति, रामः अपि इत्यस्ति, उभयत्र किं भवति इति पश्यामः चेत् रामर् अपि इत्यस्ति। रामर् अपि इति यदा अस्ति तदा अग्रे अकारः अस्ति चेत् तत्र केनचित् सूत्रेण, वस्तुतः एकं सूत्रं न, तत्र बहूनि सूत्राणि सन्ति, इट् इस् बोत् आफ् दीस् आर् पाथ्वेस्, ओके। सो रामर् अपि इति आरभ्य कानिचन सूत्राणि भवन्ति चेत् तत्र रामोऽपि इति रूपं सिद्ध्यति। तत एव आरभ्य केवलं रेफस्य विसर्गः क्रियते चेत् रामः अपि इति रूपं भवति इति, सा एव प्रक्रिया अस्माभिः ज्ञातव्या। एवमेव तत्र तच्च इत्यस्ति, तत् च इत्यस्ति, तत्र वस्तुतः वयं किञ्चित् पूर्वं गच्छामः चेत् तद् इति प्रातिपदिकं, दकारान्तः पुल्लिङ्गः तद् शब्दः, तत्र तद् च इति दकारः अस्ति। संहिता अस्ति चेत् तत्र भिन्नानां सूत्राणां प्रवृत्तिः भवति, तच्च इति रूपं सिद्ध्यति। नास्ति चेत् दकारस्य तकारः भवति, तत् च इति रूपं सिद्ध्यति। एवं च सर्वत्रापि हल्सन्धिं वा विसर्गसन्धिं वा कर्तुं वयं यत् रूपं जानीमः, इदानीं तत् च इति वयं जानीमः, तच्च इत्यपि जानीमः, रामः अपि इति जानीमः, रामोऽपि इत्यपि जानीमः, किन्तु ततः पूर्वतनं किञ्चिद् रूपम् अस्माभिः ज्ञातव्यं भवति सन्धिं कर्तुं, पाणिनीयक्रमेण सन्धिं कर्तुं। सामान्यतः व्यवहारे एवमेव वदन्ति चेत् सत्यं, तत्तु व्यावहारिकस्तरे चलति, किन्तु शास्त्रदृष्ट्या यदा पश्यामः, यदा सूत्रक्रमेण वयं सन्धिं कर्तुम् इच्छामः, तदा किञ्चित् पूर्वतनरूपं ज्ञातव्यं भवति। इतः आरभ्य कथं परिवर्तनं भवति इति अस्माभिः ज्ञातव्यं। तत्र किञ्चित् क्लेशः भवति आरम्भिकस्तरे, महान् क्लेशः इति नास्ति। सामान्यतः हल्सन्धिषु प्रातिपदिकरूपं भवति, कदाचित् अग्रे एव वक्ष्यामि। विसर्गसन्धिषु सामान्यतः पूर्वं तत्र रेफः, ततोपि पूर्वं प्रायेण सकारः भवति।
बट बिफोर स्टडीइंग हल संधिज और विसर्ग संधिज यू शुड बी रेडी टू टेक वन स्टेप बैकवर्ड विच यू डू नॉट नो. ओके, मेनी टाइम्स यू विल नॉट नो दट विच इज एक्सपेक्टेड. यतोहि अस्माभिः शब्दानां वा तिङन्तानां वा सुबन्तानां वा संपूर्ण प्रक्रिया एतावता नाधीत. अतः वस्तुतः वयं यदा अष्टाध्याय्याः अन्तिमघट्टे स्मः तदा इतः पूर्वं बहूनि कार्याणि कृतानि सन्ति. तेषां सर्वेषां ज्ञानम् अस्माकं नास्ति. पूर्णं ज्ञानम् अपेक्षितम् इत्यपि न, किन्तु किञ्चित् अधिकं ज्ञानं भवेत्. तत् प्राप्तुम् अस्माभिः कश्चित् प्रयत्नः करणीयः. अभ्यासं कुर्मः, अभ्यासकरणेन निश्चयेन ज्ञायते. बट् अस्य मनसि इदं सर्वदा भवेत्. वेर् आर् यू स्टार्टिङ्ग् फ्रम्? एतत् प्रारम्भरूपं, प्रारम्भरूपम् इस् मै टर्म्. इट् इस् नाट् अ टेक्निकल् टर्म्. इट् इस् नाट् फौण्ड् एनिवेर्. Just saying the starting point is not this one. It is not tat plus cha, you will not get tat cha. There is some other starting form where we start and then we follow the process to get tat cha. So for now we will see what happens in samhita. संहितायाः अभावे किं भवति तत् बहु सरलम् अस्ति, अन्ते कदाचित् वदामि. किन्तु प्रारम्भं कृत्वा ततः संहितायां संधिं कृत्वा कथं रूपं भवति इति वयं ज्ञातुं शक्नुमः. ओके, सो ओके, वाट् इस् अवसान? ऐ शुड् नाट् हव् मेन्शन् द वर्ड्. डोण्ट् वरि अबौट् इट्. वेन् इट् इस् रिक्वैर्ड् ऐ विल् डिफैन् इट् फुल्ली. ओके, यदि अवसानम् इत्युक्ते किम् इति अपेक्ष्यते तदा अहं वदामि. दट् इस् जस्ट् अनदर् वे आफ् संहिताभाव. ओके, अवसानं किम् इति अग्रे वयं निश्चयेन जानीमः. नौ कमिङ्ग् टु दिस् प्रारम्भरूपम्, एस् ऐ सेड् इट् इस् नाट् अ यूसबल् फार्म्. ओके, सम्बडि इस् आस्किङ्ग् इस् इट् अ यूसबल् फार्म्? नो, इट् इस् नाट्. इट् इस् आक्चुअलि एन् इण्टर्मीडियट् फार्म् where this branching happens. Okay, I am only taking one step backward. If you look at any prakriya, say for example if you look at this ramar, kevalam nidarshanartham yadi aham pradarshayami, kimasti adau kutaha arambhah iti chet ram ityasmat arabhyate. Ram iti dhatuh asti, ततः घञ् इति प्रत्ययः भवति, ततश्च तस्य दीर्घः भवति, राम इति भवति. तदनन्तरं तत्र सु इति प्रत्ययः भवति, राम सु इति भवति. तदनन्तरं तत्र उकारः इत्सम्यकः, तस्य लोपः राम सु इति भवति. तदनन्तरं रामर् इति भवति. अस्तु वा? एतावन्त अस्ति. एतत् सर्वं ज्ञात्वा एव अहं सन्धिं पठामि इति चेत् न शक्यते. अतः प्रारम्भरूपम् इति चेत् हल् सन्धेः अथवा विसर्गसन्धिप्रक्रियायाः प्रारम्भरूपम् इत्येव अर्थः. सो इट् इस् नाट् द अब्सल्यूट् स्टार्टिङ्ग् पायिण्ट्. इट् इस् जस्ट् दट् ब्राञ्चिङ्ग् पायिण्ट् वेर् there are two different things which will possibly happen. Okay, so what I mean to say is you cannot start with ramaha api and get to ramopi. You have to start from ramar api and then get to ramopi. So this ramar api, the point where you can start the sandhi karya, is what I am referring to as prarambha rupam. Hope it's very clear. Okay, please don't ask many questions right now. We are just entering hal sandhi prakaranam. If you ask me right now, how do I get ramaha api ramopi, I cannot tell. Okay, that is what I am trying to begin to tell. So please have patience, we will get there. Yada vayam hal sandhi prakaranam visarga sandhi prakaranam samapayamaha tavata etat sarvam katham bhavati iti jnayate. Idanim na jnayate. मया इदानीं किम् उच्यते
इति चेत् एतावता हल्सन्धिषु यथा तत् प्लस् च तच्च इति क्रियते तथा इदानीं मा कुर्वन्तु इत्येव उच्यते। अन्यत् किमपि उपयुज्य अस्माभिः सन्धिः ज्ञातव्यः। तत् किम् इति वक्तुम् अहं प्रयत्नं करोमि। ओके अग्रे गच्छामः। अत्र ये प्रश्नाः सन्ति प्रायेण इदानीम् अहम् उत्तरं दातुं न शक्नोमि। तत्र प्रारम्भरूपं किम् इति इदानीं प्रश्नः। किं कर्तुं? हल् सन्धिं कर्तुं। वेर् डु वि स्टार्ट् टु डू द हल् सन्धि फ्रम् इस् द क्वश्चन्। दट् इस् द ओन्ली क्वश्चन्। वेन् ऐ से प्रारम्भ, इट् इस् नाट् द से द आरम्भ आफ् सृष्टि। सो इट् इस् नाट् द आरम्भ आफ् द डिरैवेशन् प्रोसेस्। इट् इस् जस्ट् अ पायिण्ट् फ्रम् वेर् वि स्टार्ट् टु मेक् श्योर् वि गो आन् द रैट् पात्। इट् इस् जस्ट् वन् स्टेप् बेक्वर्ड् फ्रम् वेर् वि वुड् नार्मलि स्टार्ट्। तावदेव, यथा वयम् अभ्यासं कुर्मः तथा इदं ज्ञायते। कुत्रः प्रारम्भः करणीयः इति चेत्, सामान्यतः समासेषु वा अथवा प्रथम एकवचने प्रातिपदिकरूपं। हल् सन्धिं कर्तुम् इदम् अत्यन्तं मुख्यं भवति। हल् सन्धीनां रूपाणि प्रायः सर्वैः ज्ञायन्ते इति आशासे। यदि न ज्ञायते कृपया गत्वा सामान्य हलन्तशब्दाः ये सन्ति तेषां रूपाणां पुनरावर्तनं कुर्वन्तु। प्लीज् रिवैस् द अट् लीस्ट् द कामन् हलन्तशब्दास्। इफ् यु डोण्ट् नो द हलन्तशब्दास् एण्ड् देयर् प्रातिपदिकस्, यु विल् फैण्ड् हल् सन्धि वेरि डिफिकल्ट्। इदानीम् अहं भिषक् भिषजौ भिषजः इति वदामि चेत् तत्र प्रातिपदिकं किम् इति ज्ञातव्यम्। शरत् शरदौ शरदः, मरुत् मरुतौ मरुतः, कः भेदः? शरत् शरदौ शरदः इत्यत्र दकारान्तः शब्दः, मरुत् मरुतौ मरुतः इत्यत्र तकारान्तशब्दः। तत्र प्रातिपदिकं किम् इति निश्चयेन ज्ञातव्यम्। प्रातिपदिकज्ञानं नास्ति चेत् बहु क्लेशः भवति। यथा तद्, यद्, अस्मद्, युष्मद्, शरद्, सुहृद्, एते सर्वे शब्दाः दकारान्तशब्दाः। यद्यपि उपयोगवेलायां वैसे तत् ते तानि, ओके, ऐसे शरत्, ऐसे सुहृत् अस्ति, किन्तु तत्र प्रातिपदिकं दकारान्तम् अस्ति। एवमेव मरुत्, जगत्, भगवत्, महत्, पठत्, बुद्धिमत्, एते सर्वे शब्दाः तकारान्तशब्दाः। तकारान्तशब्देषु दकारान्तेषु विशिष्य बहूनां भ्रमः भवति। कृपया एकवारं पश्यन्तु, एते शब्दाः दकारान्ताः, इमे शब्दाः तकारान्ताः। एवमेव अन्ये अपि सन्ति, समिद्ध, युध्, क्षुध् इति धकारान्तशब्दाः। समित्, समिधौ, समिधः, युत्, युधौ, युधः, क्षुत्, क्षुधौ, क्षुधः। अप् शब्दः अस्ति, आपः, अपः, अद्भिः इति पकारान्तशब्दः। अनुष्टुभ् इति भकारान्तशब्दः, अनुष्टुप्, अनुष्टुभौ, अनुष्टुभः। षष् इति षकारान्तशब्दः, षट् इति वदामः, किन्तु षट् इत्यारभ्य वयं सन्धिं कर्तुं न शक्नुमः। तत्र सर्वत्रापि षष् इत्यस्मादेव आरम्भः करणीयः भवति। ओके, कदाचित् सर्वदा प्रातिपदिकम् एव स्वीकरणीयम् इति न, तदपि वदामि। कदाचित् यथा वाच् शब्दः अस्ति, किन्तु तत्र वाक् इत्येव वयं सन्धौ आरम्भं कुर्मः। इफ् यु वाण्ट् टु डू सन्धि फार् एनी वर्ड् स्टार्टिङ्ग् वित् वाक्, रैट्, से वाग्वादः, वाग्देवी इत्यादि, तत्र ककारात् आरम्भः क्रियते। चकारान्तः शब्दः, चकारान्तः स्त्रीलिङ्गः वाच् शब्दः, किन्तु तत्र एकं सूत्रमस्ति, चोः कुः इति। चवर्गान्तस्य कवर्गादेशः भवति। तत् सूत्रम् अत्र नास्ति, हल् सन्धिप्रकरणे नास्ति। अतः वि विल् अस्यूम् दट् इट् इस् डन् अण्ड् यु केन् स्टार्ट् वित् वाक्। सिमिलर्ली फार् जलमुच्,
यू कैन स्टार्ट विथ जलमुख, वणिज स्टार्ट विथ वणिग, भिषज स्टार्ट विथ भिषग्। सो जकारः अस्ति चेत् तत्र गकारः, चकारः अस्ति चेत् ककारः इति सामान्यतः भवति। केचन अन्ये विशिष्टः यथा दिश, दृश, तादृश, तत्रापि अन्ते गकारः भवति। विसर्गः यत्र अस्ति तत्र सकारम् उपयुज्य वयं कर्तुं शक्नुमः। ऐ एम् टाकिङ्ग् अबौट् हल् सन्धि। वेन् वि गो इन् टु विसर्ग सन्धि वि विल् गो इवन् फर्दर्, बट् फार् नौ फार् हल् सन्धि सो रामस्, हरिस्, कृष्णस् इत्यादि आरम्भः क्रियते। प्लीज् नोट् दिस् इस् प्योर्ली फार् युवर् कन्वीनियन्स् टु अवाय्ड् lot of confusion. I am just giving this list. My advice, whenever you are solving the exercise for hal sandhis, please have this list on hand. So idam slide kutrachit rakshantu atra drishtva itah arambham kurvantu kimartham iti prashnah idani mastu agre vayam janimah kimartham ityasya uttaram asti kintu idanimeva tad vaktum na shakyate. It is like, say, mathematics. In high school mathematics, you just learn to use a formula and then get the solution. That is all you need. You don't need to learn how to derive that formula. Is that formula correct or wrong? If you ask that questions at 8th standard, unless you are an exceptional prodigy, it is very difficult to understand. किमर्थम् इति सर्वस्यापि उत्तरम् अस्ति, किन्तु अहम् इदानीम् अस्मिन् स्तरे तेषाम् उत्तरं दातुं न शक्नोमि। तर्हि किं करणीयम्? इदानीं प्राक्टिकलि हल् सन्धिं कर्तुम् इतः आरम्भः करणीयः। सो इफ् ऐ गिव् अ क्वश्चन् लैक् भगवद्गीता, वेर् डु यु स्टार्ट्? भगवत् प्लस् गीता इति आरम्भः करणीयः। किन्तु शरद् ऋतुः, भगवद्गीता शरद् ऋतुः इति उभयं समानं श्रूयते, किन्तु शरद् ऋतुः इति यदि शब्दः अस्ति तर्हि शरद् ऋतुः इत्येव आरम्भः करणीयः, शरत् ऋतुः इति आरम्भः न करणीयः। इस् दट् पायिण्ट् क्लियर्? इस् आल् ऐ वाण्ट्। हा, अत्र चलमुच् इत्यस्ति, दिस् इस् जलमुच्, सोरि। So please correct this. Jakarah tatra, adau jakarah, jalamuchityatra. Okay. So arambhah itah karaniyah ityeva uchyate. Tavat avagatya अभ्यासान् कुर्वन्तु, यथा यथा अभ्यासाः क्रियन्ते तथा तथा इतोपि सम्यक् ज्ञानं भवति। तत्र अन्यविभक्तिरूपाणि, अत्र प्रथमा एकवचने इत्युक्ते मरुत्, जगत् इत्यादि शब्देषु तथा स्वीकरणीयं सर्वत्र न। इदानीं रामात्, रामान् इत्यादि शब्दाः अन्यविभक्तिरूपाणि चेत् तत्र राम इति प्रातिपदिकात् नारम्भणीयम्। ओके, सो तत्र तथैव भवति। विशिष्टानि रूपाणि, विद्वान् इति अस्ति चेत्, विद्वान् प्लस् किमपि लिखति इत्यस्ति चेत् तत्र सर्वत्र प्रातिपदिकं स्वीकुर्वन्तु इति नोच्यते। समासे प्रातिपदिकं भवति, प्रथमैकवचने एस्पेशलि वेर् द प्रथमा एकवचन इस् वेरि सिमिलर् टु द प्रातिपदिक, सो देर् यु विल् टेक् द प्रातिपदिक। Again, this is very, very, very vague slide. Please don't think that this is the final word. It is just a clue to help you start out. As and when we go on, you will understand more. Okay. Etavata kim jnatam hal sandhau asmabhihi sandhehe prarambhaha prayaha atra kriyate ityetavat jnatam. इतोपि एकः मुख्यः अंशः हल्सन्धीनां विषये ज्ञातव्यः। यथा मया उक्तं, तत्र प्रायेण सर्वाणि हल्सन्धिसूत्राणि त्रिपाद्यां सन्ति। त्रिपादी स्मर्यते इति मन्ये, अष्टमाध्यायस्य द्वितीयतृतीयचतुर्थपादाः त्रिपादी इति उच्यन्ते, तत्र पूर्वत्रासिद्धम् इति अधिकारः भवति।
त्रिपाद्यां पूर्वं प्रति परं शास्त्रम् असिद्धम्। अतः इदानीं यत्र भिन्नानां सूत्राणां प्रसक्तिः अस्ति, इफ् यु हाव् टु चूस् विच् सूत्र टु अप्लै, तत्र पूर्वतनं सूत्रमेव आदौ प्रवर्तते। परत्र विद्यमानं सूत्रम् असिद्धं भवति, अतः पूर्वतनं सूत्रम् एव आदौ करणीयं भवति। उदाहरणार्थं तत्र जगत् प्लस् जननी इत्यस्ति, जगत् शब्दः जननी इति। अत्र इदानीं जष्त्वं जष्त्वसन्धिः करणीयः वा श्चुत्वसन्धिः करणीयः वा इति प्रश्नः। प्रायः जष्त्वं श्चुत्वम् इत्यस्य ज्ञानमस्ति इति मन्ये। तृतीयवर्णस्य आदेशः जष्ट्वसन्धिः, चवर्ग तक तवर्गवर्णस्य स्थाने चवर्गवर्णस्य आदेशः श्चुत्वसन्धिः इत्युच्यते। अत्र किं करणीयम् इति प्रश्नः भवति। तत्र जष्ट्वम् इत्युक्ते तकारस्य स्थाने दकारः भवति, तृतीयवर्णः। तत्र सूत्रस्य संख्या अस्ति 8 to 39। अष्टमाध्यायस्य द्वितीयपादे सूत्रमस्ति, सूत्रम् अद्यैव अनन्तरं पश्यामः। श्चुत्वसन्धिः इत्युक्ते किं भवति? तकारस्य स्थाने चकारादेशः भवति। तस्य सूत्रसङ्ख्या अस्ति 8440। अष्टमाध्यायस्य चतुर्थपादे 44 सूत्रमस्ति। इदानीं किं करणीयम् इति प्रश्नः। उभयं सूत्रं त्रिपाद्यामस्ति इत्यतः जष्ट्वं प्रति श्चुत्वम् असिद्धम्। जष्ट्व डज़ नॉट रिकग्नाइज श्चुत्व एट ऑल, इट डजंट थिंक, इट डजंट नो दैट देयर इज श्चुत्व। जष्ट्वस्य दृष्ट्या तदेव अन्तिमं सूत्रम्। अतः किं भवति? आदौ जष्ट्वमेव करणीयम्, तदनन्तरं श्चुत्वं करणीयम्। तदा किं भवति? जगत् जननी, तत्र तकारस्य स्थाने जष्ट्वं कुर्मः चेत् दकारः आदेशः भवति, जगद् जननी। तदनन्तरं दकारस्य इदानीं चवर्गवर्णः, अत्र तकारस्य श्चुत्वं कुर्मः चेत् साक्षात् चकारः भवति, प्रथमः वर्णः प्रथमः वर्णः। अत्र तु दकारं कृत्वा दकारस्य श्चुत्वं कुर्मः चेत् तत्र जगज् जननी। 8 to 39 कम्स् फस्ट् अण्ड् देन् 8440। पूर्वतनं सूत्रमेव आदौ करणीयं, तदनन्तरमेव परसूत्रं करणीयम्। आदौ एव वयं कर्तुं न शक्नुमः। सो दिस् आर्डर् आफ् सूत्रस् यु शुड् आल्वेस् रिमेम्बर्। सामान्यतः जगत् प्लस् जननी जगज्जननी इति उत्तरं वदामः, श्चुत्वसन्धिः इति वदामः, तत्र केवलं श्चुत्वं नास्ति। आदौ जष्त्वं करणीयं, तदनन्तरमेव श्चुत्वं करणीयं, श्चुत्वम् असिद्धं भवति। ओके, सो दिस् मेटर्स् इन् आल्मोस्ट् आल् हल् सन्धीस् वेरि वेरि इम्पार्टेण्ट्। यु आर् इन् त्रिपादि, त्रिपाद्यां स्मः इति स्मृत्वा आदौ पूर्वतनं सूत्रं करणीयं, तदनन्तरमेव अनन्तरं तद यत् सूत्रमस्ति तत् करणीयम् इति। अंशद्वयं हल्सन्धिषु स्मर्तव्यं। प्रथमं किं? कुतः आरम्भः करणीयः? सो जगत् इत्यत्र वस्तुतः प्रातिपदिकमपि तकारान्तम्, अत एव जगत् प्लस् जननी इति आरम्भः क्रियते। यदि अन्यत् रूपम् अस्ति, यथा उदाहरणार्थम् अस्मज्जननी, तदा अस्मद् जननी इत्येव आरम्भः करणीयः। तत्र आरम्भः कुतः भवति इति प्रथमं, सूत्रस्य क्रमः केन क्रमेण सूत्राणां प्रवृत्तिः भवति इति द्वितीयः। इदम् उभयं मनसि निधाय एव सर्वदा हल्सन्धिः करणीयः, एवमेव अग्रे विसर्गसन्धिः। इदानीं वस्तुतः वयं सूत्रं पश्यामः। हल्सन्धिषु प्रथमं सूत्रमस्ति झलां जशोन्ते। वस्तुतः लघुसिद्धान्तकौमुद्याम् इदं प्रथमं न, हल्सन्धिप्रकरणं पश्यन्ति चेत् तत्र श्चुत्वसूत्रम् एव आदौ दीयते।
किन्तु तेन महान् भ्रमः भवति, अतः मया तत्र किञ्चित् परिवर्तनं कृतमस्ति सूत्रक्रमे। आदौ जष्त्वं चर्त्वं, तदनन्तरमेव अन्येषां सन्धीनां परिचयः। यु विल् अण्डर्स्टाण्ड् लेटर् दिस् ईस् द आर्डर् यु नीड् टु अण्डर्स्टाण्ड् टु अप्लै द सूत्रस् करेक्ट्लि। अतः झलां जशोन्ते इति सूत्रम् अष्टमाध्यायस्य द्वितीयपादे अस्ति। So the moment you look at it, you should realize that the entire 8-4 asmabhihi yasya parayanam kritam tat sarvam api asiddham. Ataha halsandhau yada padam sthapayamaha adau jashtvasya avakashaha asti chet jashtvameva karaniyam. You cannot cross jashtva and go. So the first step in most of the halsandhis would be jhalam jashonte. कारणद्वयम्, एकं तु अष्टमाध्यायस्य द्वितीयपादे अस्ति, अतः अन्यानि सर्वाणि हल्सन्धिसूत्राणि प्रायेण सर्वाणि असिद्धानि सन्ति, अतः आदौ जष्ट्वं क्रियते इति एकं कारणं। द्वितीयमस्ति अत्र अग्रे कः वर्णः अस्ति इति निमित्तं नापेक्ष्यते। सूत्रं पश्यामः, झलां जशोन्ते इति सूत्रं पदस्य इति अधिकारः अस्ति, पूर्वत्रासिद्धम् इत्यपि अधिकारः अस्ति। झलां जशः अन्ते इति पदत्रयं सूत्रे अस्ति। झलाम् इति षष्ठी विभक्तौ बहुवचनं, जशः जश् जशौ जशः प्रथमा विभक्तौ बहुवचनं, जश्वर्णाः इत्यर्थः। जबगडदश् प्रत्याहारः, अन्ते इति सप्तमी, कस्य अन्ते, पदस्य अन्ते, पदान्ते झलां जशः स्युः इति सूत्रार्थः। पदान्ते पदं, पदस्य अन्ते झल्वर्णानां स्थाने जश्वर्णाः आदेशाः भवन्ति। एज यू कैन सी देर इज नो निमित्त, पूर्वं वा परं वा कः वर्णः भवेत् इति निमित्तं नास्ति। किमुच्यते अनेन सूत्रेण, पदस्य अन्ते झल्वर्णाः सन्ति चेत् तेषां स्थाने जश्वर्णाः आदेशाः भवन्ति। वागीशः इति उदाहरणं दीयते, पश्यामः। पूर्वनिमित्तं वा परनिमित्तं वा, नीदर् आफ् देम् इस् रिक्वैर्ड् फार् जष्ट्वा। अग्रे कः वर्णः, चिन्ता नास्ति, यः कोऽपि वर्णः भवतु। पूर्वं कः वर्णः अस्ति, यः कोऽपि भवतु। पदान्ते झल् वर्णः अस्ति चेत् अलं, तत्र झलां जशोन्ते इति जष्ट्वं भवितुम् अर्हति। झल् इत्युक्ते किम्? झभञ् घढदश् जबगढदश् खप चठत चटतौ कपै शशसर् हल्, सर्वेषां वर्गाणां प्रथम द्वितीय तृतीय चतुर्थवर्णाः श ष सः, एते सर्वेपि झल् वर्णाः भवन्ति। जश् इत्युक्ते तु वर्गस्य तृतीयवर्णः। सो वर्गस्य यः कोऽपि वर्णः भवतु प्रथम द्वितीय तृतीय चतुर्थेषु, तस्य स्थाने वर्गतृतीयः आदेशः भवति इति अस्य सूत्रस्य अर्थः। अत्र षष्रसाः इत्यपि सन्ति, तत्र षकारस्य सकारस्य हकारस्य वा जष्ट्वं न भवति। यद्यपि झल् इति प्रत्याहारे ते वर्णाः अन्तर्भवन्ति, तथापि एतेषां त्रयाणां वर्णानां जष्ट्वं न भवति। किमर्थम् इति चेत्, जष्ट्वस्य अपवादभूतानि कानिचन कार्याणि सन्ति, अथवा जष्ट्वात् पूर्वमेव अन्यत् किमपि कार्यं भवति। तत् किम् इति अधुनैव मास्तु, यु केन् जस्ट् रिमेम्बर् दट् जष्ट्वा अप्लैस् ओन्ली फार् द वर्गीय व्यञ्जनस्, फस्ट् फोर् लेटर्स् आफ् अ वर्ग आर् षकार, षकार मूर्धन्यषकारस्य जष्ट्वं भवति, वर्गेषु आद्यानां चतुर्णां जष्ट्वं भवति। जष्ट्वम् इत्युक्ते किम्? वर्गस्य तृतीयवर्णः आदेशः भवति इत्यर्थः। पदान्ते झल् वर्णः अस्ति चेत् झलाम् इति षष्ठी, तस्य स्थाने जश्
जशः इति बहुवचनं झल् जश् प्रथमा विभक्तिः आदेशः भवति इति सूत्रस्य अर्थः उदाहरणं पश्यामः वाक् ईशः इत्यस्ति तत्र पदान्ते झल् सो वी डोंट नीड टू वरी अबाउट व्हाट इज हियर पदान्ते वाक् इति पदं कथं पदं समासः अस्ति वाचाम् ईशः इति अतः पदान्ते ककारः झल् वर्णः तस्य स्थाने जश् इत्युक्ते तस्यैव वर्गस्य तृतीय वर्णः गकारः आदेशः भवति पदान्ते ककारस्य स्थाने गकारादेशः वागीशः इति भवति अत्र कश्चित् प्रश्नः भवत्येव यतोहि सामान्यतः वयं यदा जष्ट्वसन्धेः नियमं पठामः किमुच्यते स्वरे मृदुव्यञ्जने वा परे जष्ट्वं भवति इति सामान्यतः उच्यते किन्तु पाणिनीय व्यवस्थायाम् अग्रे यः कोऽपि वर्णः भवतु जष्ट्वं भवति इफ् यु जस्ट् हाव् वाक् तत्र ककारस्य स्थाने गकारः भवति तदेव बहु मुख्यमस्ति झलां जशोन्ते इत्यत्र अग्रे कः वर्णः इति नास्ति केवलं वाक् इत्यस्ति चेदपि वाग् इति भवति अग्रे यत्किमपि पदं भवतु तत्र जष्ट्वं भवति सो पश्यामः चेत् तत्र स्वरः अस्ति वाग् ईशः सो वाक् ईशः इत्यस्ति चेत् तत्र वाग् ईशः इति भवति हश् हश् इत्युक्ते मृदुव्यञ्जनं तत्रापि वाक् इत्यस्य स्थाने वाग् भवति वाग् विवादः तत्र वकारः मृदुव्यञ्जनं कर्कशव्यञ्जनम् अस्ति चेदपि जष्ट्वं भवति वाक् प्लस् पतिः वाग् पतिः इति भवति किन्तु तत् अनन्तरं जष्ट्वानन्तरं अग्रे कर्कशव्यञ्जनम् अस्ति चेत् कर्कशव्यञ्जनम् इत्युक्ते खर् वर्णः तत्र पुनः चर्त्वं भवति चर्त्वसन्धिं वयम् अग्रिमवर्गे पश्यामः पुनः चर्त्वसन्धिं कृत्वा गकारस्य स्थाने ककारः क्रियते अतः वाक्पतिः इति श्रूयते सो वेरेवर् देर् इस् कर्कशव्यञ्जन तत्रापि अत्र क्रमे जष्ट्वं भवति जष्ट्वानन्तरं चर्त्वं भवति अतः स्वरे मृदुव्यञ्जने परे जष् वर्णः श्रूयते यु आक्चुअलि हियर् द थर्ड् लेटर् ओन्ली वेन् फालोड् बै अ स्वर और् अ मृदुव्यञ्जन किन्तु जष्ट्वसन्धिः झलां जशोन्ते इति सूत्रं तु सर्वत्रापि प्रवर्तते अग्रे यः कोऽपि वर्णः भवतु जष्ट्वसन्धिः भवति झलां जशोन्ते इति सूत्रेण जष्ट्वं करणीयमेव जष्ट्वं कृत्वा तदनन्तरं चर्त्वं कर्तुं शक्यते अतः वाक्पतिः इति पश्यामः चेत् तत्र न ज्ञायते किन्तु तत्र जष्ट्वं चर्त्वम् इति निश्चयेन भवति इदं बहु अपेक्षितमपि अस्ति डोण्ट् फील् दट् इट् इस् रिडण्डेण्ट् देर् इस् अ लाट् आफ् रीसन्स् वेर् वी नीड् टु डू इट् अत्र तु साक्षात् अत्र पश्यामः चेत् न ज्ञायते किन्तु तत्र बहुधा मध्ये बहवः विषयाः सन्ति अतः सो एज़ ऐ सेड् देर् इस् अ बिट् आफ् अन्लर्निङ्ग् अण्ड् रीलर्निङ्ग् सामान्यतः अस्माभिः किम् अधीतम् आसीत् स्वरे मृदुव्यञ्जने वा परे जश्वर्णः आदेशः भवति स एव जष्ट्वसन्धिः इति पूर्वम् अधीतम् इदानीं तत् स्वरे मृदुव्यञ्जने परे इति नास्ति पदान्ते इत्येव अस्ति झलां जशोन्ते इत्यनेन पदान्ते झल् वर्णः अस्ति चेत् तस्य स्थाने जष्ट्वं भवति सर्वत्र भवति इर्रेस्पेक्टिव् आफ् वाट् कम्स् अहेड् ओके सो एकः पूर्वपरयोः प्लीस् फर्गेट् एकः पूर्वपरयोः वी हेव् कम् फार् अवे फ्रम् द अधिकार एकः पूर्वपरयोः इति केवलं षष्ठाध्याये प्रथमपादे एव It is only between 6
184 and 6111. In hal sandhi there is no ekadesha. Okay. Atra ekadeshaha nastyeva kevalam halvaranasya eva adeshaha. Saha halvaranaha purvam kadachit bhavati kadachit param bhavati kintu hal sandhishu ekadeshaha nasti. Varanasya eva adeshaha bhavati. Okay. हाँ, वाक इति केवलस्य पदस्य प्रयोगः चेत् जष्ट्वं करणीयं वा कर्तुं शक्यते संहिता नापेक्ष्यते जष्ट्व संधौ तत्र पश्यन्ति चेत् संहिताधिकारः नास्ति. सो जष्ट्व डज नॉट कम इन संहिताधिकार. अतः अत्र अग्रे किमपि अस्ति वा न वा तत्र जष्ट्वं भवत्येव. इट्स अ वेरी वेरी यूनिक संधि. उत्तमः प्रश्नः. संहिताधिकारः अत्र नास्ति. केवलं वाक् इत्यस्ति चेदपि जष्ट्वं भवति. अग्रे यत्किमपि भवतु स्वरः वा मृदुव्यञ्जनं वा कर्कशव्यञ्जनं वा सर्वत्रापि जष्ट्वं भवति. ओके. उदाहरणानि पश्यामः. सत् शब्दः अस्ति चेत् तत्र सद् इति भवति. अत्र पदं ज्ञातुं मया अत्र सदाचारः इति दत्तं. किन्तु अत्र यत्किमपि भवति सदाचारः सद्विद्या सत्सङ्कल्पः यत्किमपि भवतु सत् इत्यत्र तकारस्य स्थाने दकारः भवति. भगवत् इत्यस्य स्थाने भगवद् तकारस्य दकारः भवति. भगवद्गीता इत्यत्र श्रूयते किन्तु तत्र गकारः नापेक्ष्यते जष्ट्वसन्धिं कर्तुम्. अच् इत्यस्ति चेत् तत्र अज् चकारस्य जकारः अजन्तः इत्यादि व्यवहारः अस्ति. षष् इत्यस्ति चेत् किं भवति षकारस्य षकारः मूर्धन्यः ऋटुरषाणां मूर्धा. तत्र मूर्धन्यः जश्वर्णः कः डकारः. टवर्गः अपि मूर्धन्यः. अतः स्थानसाम्यात् षकारस्य डकारः भवति. सो षष् आननः षडाननः तत्र षकारस्य डकारः भवति. अनुष्टुभ भकारः भकारस्य बकारः भवति. अनुष्टुभवृत्तम् इत्यादि. तद् इत्यस्ति चेत् तद् इत्येव भवति. वस्तुतः मध्ये तत्र तद् इत्यस्ति चेत् तत्रापि सोऽपि झल्वर्णः. तत्र जश् इति चेत् तदेव भवति. सो वेरी टेक्निकलि तत्रापि भवति जष्ट्वं किन्तु भेदः न ज्ञायते. यु विल् नाट् सी अ डिफरेन्स् सो वी वोण्ट् नार्मली काल् इट् औट् बट् फार् यूनिफार्मिटि सर्वत्रापि झलां जशोन्ते इत्यस्य प्रवृत्तिः भवति. सर्वत्रापि वर्गतृतीयः आदेशः भवति. स्थानतः आन्तरतम्यात् तस्यैव वर्गस्य तृतीयः. तस्य वर्गस्य तृतीयः. तकारः दन्त्यः दकारः दन्त्यः इत्यादि. मूर्धन्यस्य षकारस्य मूर्धन्यः डः इति जष्ट्वसन्धिः. सत्सङ्गः सत्सङ्कल्पः सत्यमेव. यथा मया अत्र उक्तं यथा वाक्पतिः तत्र पुनः चर्त्वसन्धिः भवति किन्तु जष्ट्वं भवति जष्ट्वानन्तरं चर्त्वं भवति इत्येव. वेर् एवर् यु डोण्ट् हियर् दत् द इफ् यु हियर् द तकार इट् मीन्स् देर् इस् अनदर् सन्धि विच् हेस् हेपन्ड्. आदौ जष्ट्वं भवत्येव जष्ट्वानन्तरं चर्त्वं भवति. अत एव अस्माभिः आदौ जष्ट्वं चर्त्वं च अधीयते. षकारस्य डकारः भवति. झलां रेफर्स् टु द लास्ट् वर्ण. पदान्ते इत्यस्ति किल. अन्ते इति सूत्रे एव अस्ति. पदस्य अन्ते पदान्ते. पदान्ते झलां जश् अस्ति. अनुष्टुप् इति आफ्टर् दिस् बकार. सी हियर् यु सी द क्लियर् डिफ्रेन्स्. तत्र किं भवति यदा वयम् एवं कुर्मः तकारः तकारस्य दकारः. अग्रे सत्कार्यम् इत्यस्ति चेत् अत्र पुनः तकारः भवति. अग्रे चर्त्वसन्धिः. तत्र पूर्वमपि तकारः अन्तेपि सत्कार्यं तकारः. भेदः न ज्ञायते.
किन्तु अत्र भेदः ज्ञायते अनुष्टुभ इत्यस्ति जष्ट्वं कृत्वा अनुष्टुब् इति भवति अग्रे अनुष्टुप् छन्दः तत्र पकारः अपि भवति सो भ बिकम्स् ब विच बिकम्स् प अतः जष्ट्वस्य चर्त्वस्य भेदः कदाचित् ज्ञायते कदाचित् न ज्ञायते ओके तदेव अस्माभिः अत्र अस्मिन् हल्सन्धिप्रकरणे ज्ञातव्यमस्ति अतः चिन्ता मास्तु इदानीम् अन्यत्र यु केन् थिङ्क् आफ् अ थौसण्ड् वर्ड्स् एण्ड् ऐ एम् श्योर् देर् विल् बि लाट्स् आफ् डौट्स् वि विल् क्लियर् आल् डौट्स् बै द टैम् वि कम् टु द एण्ड् आफ् द चाप्टर् अद्य किं करणीयम् इति चेत् अत्र प्रथमं कार्यमस्ति पदान्ते जष्ट्वं कुरुत किमपि नास्ति अत्र सर्वत्रापि अन्तिमवर्णस्य जष्ट्वादेशः करणीयः तावदेव तत् प्रथमं कार्यम् अन्ते यः वर्णः अस्ति तस्य वर्गस्य तृतीयवर्णः सर्वत्रापि झलां जशोऽन्ते इति प्रवर्तते अतः सर्वत्रापि जष्ट्वं कुर्वन्तु ओके इति प्रथमः अभ्यासः अत्र सरलमेव द्वितीयः अभ्यासः सन्धिं विभजत इत्यस्ति अत्र अहम् एकं वक्तुम् इच्छामि वेदर् इट् इस् जायिनिङ्ग् सन्धि आर् स्प्लिटिङ्ग् सन्धि हल् सन्धौ आल्वेस् गो ओन्ली फार्वर्ड् डोण्ट् ट्रै टु कम् बेक् बेक्वर्ड् डिरेक्षन् इट् इस् वेरि वेरि कन्फ्यूसिङ्ग् अण्ड् नाट् रिक्वैर्ड् यद्यपि सन्धिविभागस्य प्रश्नः तथापि किं करणीयम् इदानीं भगवदाराधनम् इत्यस्ति आदौ किं करणीयं भगवद् इत्यस्ति कुतः आरम्भः इति चेत् मया पूर्वं दर्शितं तत् स्लैड् गत्वा एकवारं पश्यन्तु सो यु विल् जनरली फैण्ड् इट् देर् कथम् अभ्यासः करणीयः इति चेत् अत्र आगत्य द्रष्टव्यं भगवत् इत्यस्ति अतः भगवत् आराधनम् इति आरम्भः करणीयः भगवत् प्लस् आराधनं झलां जशोन्ते भगवदाराधनम् इत्येव सो वाट् ऐ मेण्ट् इस् अत्र न ज्ञायते यदा वयं द्वित्राणि सन्धिसूत्राणि अस्माभिः करणीयानि डोण्ट् कम् बेक्वर्ड् आल्वेस् स्टार्ट् फ्रम् दट् स्टार्टिङ्ग् पायिण्ट् एण्ड् गो फार्वर्ड् इन् द आर्डर् आफ् द त्रिपादि अत्र षडाननः इत्यस्ति कुतः आरम्भः करणीयः पुनः तत्र प्लीज् हाव् दिस् स्लैड् एस् अ रेफरेन्स् षड् इति अस्ति षष् इत्यस्ति सो षष् प्लस् आननः झलां जशोन्ते इत्यनेन जष्ट्वं षडाननः तथैव लेखनीयं सो द आन्सर् फार् षडाननः इन् दिस् क्लास् ईस् षष् प्लस् आननः इट् इस् नाट् षट् प्लस् आननः प्लीस् अण्डर्स्टाण्ड् षट् आननः ईस् नाट् द आन्सर् अकार्डिङ्ग् टु दिस् वन् ओके सो षष् प्लस् आननः षडाननः समिदाधानम् इत्यस्ति समिद् कथम् आरम्भः तत्र दृष्ट्वा एव करणीयं समिध् इति धकारान्तशब्दः समिध् प्लस् आधानं तत्र झलां जशोन्ते इत्यनेन जष्ट्वे समिदाधानं कृपया एवमेव कुर्वन्तु नो चेत् महान् भ्रमः भवति सो प्लीज् स्टार्ट् वेर् यू हाव् टु स्टार्ट् and to know where you should start please refer to that slide ha shakarasya dakarah kimartham iti chet sthane antaratamah jalam sthane jash asti tadartham eva sutre jhal iti grahanam satyam so jhal iti kimartham iti chet shakarasya api jashtvam bhavet tatra shakarasya dakarah bhavati अस्तु अद्य समापयामः अत्र मया यद्यदुक्तं तत्र अहं जानामि क्वचित् क्लारिटि इदानीमेव न प्राप्यते किन्तु यदा वयम् अध्यायं समापयामः तदा निश्चयेन ज्ञायते इदानीं तु केवलं क्रमम् अनुसृत्य कुर्वन्तु सो टु स्टार्ट् आल्वेस् रेफर् ट्रै टु अण्डर्स्टाण्ड् वेर् यु शुड् स्टार्ट् एण्ड् स्टार्ट् फ्रम् देर् जष्ट्वं
इदा अद्य तु केवलं जष्ट्वम् अन्यत् सूत्रं चिन्तनीयमपि नास्ति एकमेव सूत्रं जलां जशोन्ते कुतः आरम्भः तस्य जष्ट्वं किं भवति इत्येव अद्यतनाभ्यासस्य तात्पर्यम् येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं धन्यवादः।